गायत्री अष्टोत्तरशतनामावलि ॐ तरुणादित्यसङ्काशायै नमः ॐ सहस्रनयनोज्ज्वलायै नमः ॐ विचित्रमाल्याभरणायै नमः ॐ तुहिनाचलवासिन्यै नमः ॐ वरदाभयहस्ताब्जायै नमः ॐ रेवातीरनिवासिन्यै नमः ॐ विशेषज्ञायै नमः ॐ यन्त्राकृतविराजितायै नमः ॐ भद्रपादप्रियाय नमः ॐ गोविन्दपदगामिन्यै नमः ॐ देवर्षिगणसंस्तुत्यायै नमः ॐ वनमालाविभूषितायै नमः ॐ स्यन्दनोत्तमसंस्थानाय नमः ॐ जीमूतनिस्वनायै नमः ॐ मत्तमातङ्गगमनायै नमः ॐ हिरण्यकमलासनायै नमः ॐ हीजनाधारनिरतायै नमः ॐ योगिन्यै नमः ॐ योगधारिण्यै नमः ॐ नटनात्यैकनिरतायै नमः ॐ प्रणवाद्यक्षरात्मिकायै नमः ॐ चोरचारक्रियासक्तायै ॐ दारिद्रच्छेदकारिण्यै नमः ॐ यादवेन्द्रकुलोद्भूताय नमः ॐ तुयपथगामिन्यै नमः ॐ गायत्र्यै ॐ गोमत्यै नमः ॐ गङ्गायै नमः ॐ गौतम्यै नमः ॐ गरुडासनायै नमः ॐ गेयदानप्रियायै नम ॐ गौर्यै नमः ॐ गोविन्दपदपूजिताय नमः ॐ गन्धर्वनकराकारायै नमः ॐ गौरवर्णायै नमः ॐ गणेश्वर्यै नमः ॐ गदाश्रयायै नमः ॐ गुणवत्यै नमः ॐ गह्वर्यै नमः ॐ गणपूजितायै नमः ॐ गुणत्रयसमायुक्तायै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ गुहावासायै नमः ॐ गुणाधारायै नमः ॐ गुह्यायै नमः ॐ गन्धर्वरूपिण्यै नमः ॐ गार्ज्यप्रियायै नमः ॐ गुरुपदायै ॐ गुह्यलिङ्गाङ्गधारिण्यै नमः नमो सावित्र्यै ॐ सूर्यतनयायै नमः ॐ सुषुम्नादिफेदिन्यै नमः ॐ सुप्रकाशायै नमः ॐ सुखासीनायै नमः ॐ सुमत्यै नमः ॐ सुरपूजितायै नमः ॐ सुषुक्यवस्थायै नमः ॐ सुदत्यै नमः ॐ सुन्दर्यै नमः ॐ सागराम्बरायै नमः ॐ सुधांसु नमः ॐ सुस्तन्यै नमः ॐ सुविलोचनायै नमः ॐ सीतायै नमः ॐ सर्वाश्रयायै नमः ॐ सन्ध्यायै नमः ॐ सुफलायै नमः ॐ सुखदायिन्यै नमः ॐ सुभ्रुवे नमः ॐ सुनासायै नमः ॐ शुश्रून्यै नमः ॐ संसारार्णवतारिण्यै नमः ॐ सामगानप्रियायै नमः ॐ साध्वै नमः ॐ सर्वाभरणपूजितायै नमः ॐ वैष्णव्यै नमः ॐ विमलाकारायै नमः ॐ महेन्द्र्यै नमः ॐ मन्त्ररूपिण्यै नमः ॐ महालक्ष्म्यै नमः ॐ महासिद्ध्यै नमः ॐ महामायायै नमः ॐ महेश्वर्यै नमः ॐ मोहिन्यै नमः ॐ चोदितायै नमः ॐ मीनाक्षयै नमः ॐ मधुरावासायै नमः ॐ नगेन्द्रतनयायै नमः ॐ उमायै नमः ॐ त्रिविक्रमपदाक्रान्तायै नमः ॐ त्रिस्वरायै नमः ॐ त्रिलोचनायै नमः ॐ सूर्यमण्डलमध्यस्थायै नमः ॐ चन्द्रमण्डल नमः ॐ वह्निमण्डलमध्यस्थायै नमः ॐ वायुमण्डलसंस्थितायै नमः ॐ व्योममण्डलमध्यस्थायै नमः ॐ चक्रिण्यै नमः ॐ चक्ररूपिण्यै नमः ॐ कालचक्रवितानस्थायै नमः ॐ चन्द्रमण्डलदर्पणायै नमः ॐ ज्योत्स्नातपां लिप्ताङ्ग्यै नमः ॐ महामारुतबीजितायै नमः ॐ सर्वमन्त्राश्रयायै नमः ॐ धेन नमः ॐ पापखुन्यै नमः ॐ परमेश्वर्यै नमः इतिशीगायत्यष्टोत्तरशतनामावलिं सम्पूर्णा